71st दशकं यत्नेषु सर्वेष्वपि नावकेशी केशी स भोजशितुः इष्टबन्धुः त्वं सिन्धुजावाप्य इतीव मत्वा सम्प्राप्तवान् सिन्धुज वाजिरूपः गन्धर्वतामेषु गतोऽपि रुक्षैः नादैः समुद्वेजित सर्वलोकः भवद्विलोकावधि गोपवाटीं प्रमर्द्य पापः पुनः आपतत्त्वाम् ताक्ष्यार्पिताङ्घ्रेः तव ताक्ष्ययेष चिक्षेपवक्षो भुवि नामपादं भृगोः पदाघात कथां निशम्य स्वेनापि शक्यं तदितीव मोहात् प्रवञ्चयन् अस्य खुराञ्चलं द्राक् अमुं च चिक्षेपिथ दूरदूरं सम्मूर्छितोऽपि हि अतिमूर्छितेन क्रोधोष्मणा खादितुम् आदृतः त्वं बाहदण्डे कृतधीश्च बाहा दण्डं न्यधास्तस्य मुखे तदानीं तद्वृद्धि रुद्धश्वसनो गतासुः सप्तीभवन् अपि अयम् ऐक्यमागत् आलम्भमात्रेण पशोः सुराणां प्रसादके नूतन इव अश्वमेधे कृते त्वया हर्षवशात् सुरेन्द्राः त्वां तुष्टुः केशव नामधेयम् कंसायते शौरि सुतत्वम् उक्त्वा तं तद्वधोक्तं प्रतिरुध्य वाचाः प्राप्तेन केशि क्षपणावसाने श्रीनारदेन त्वम् अभिष्टुतो अभूः कदापि गोपैः सह काननान्ते निलायन क्रीडन लोलुपं त्वां मयात्मजः प्राप दुरन्तमायो व्योमाभितो व्योमचरोपरोधी सचोरपालाहित वल्लवेषु चोरायितो गोपशिशून् पशुंश्च गुहासु कृत्वा पिदधे शिलाभिः त्वया च बुद्ध्वा परिमर्दितो अभूत् एवं विधैश्च अद्भुतकेलिभेदैः आनन्दमूर्च्छाम् अतुलं व्रजस्य पदे पदे नूतनयन् असीमं परात्मरूपिन् पवनेशपायाः 72nd दशकं कंसोऽथ नारदगिरां व्रजवासिनं त्वाम् आकर्ण्य दीर्णहृदयः सहि कान्तिनेयम् आहूय कार्मुकमखच्छनतो भवन्तम् आनेतुम् एनम् अहिनो दहिनाथ शाय अक्रूरहेश भवदङ्घ्रि
परश्चिराय त्वद्दर्शनाक्षममनाः क्षितिपालभीत्या तस्याज्ञैव पुनरीक्षितुम् उद्यतः त्वाम् आनन्दभारम् अतिभूरितरं भभार सोऽयं रथेन सुकृती भवतो निवासं गच्छन् मनोरथ गणान् त्वयि धार्यमाणान् आस्वादयन् मुहुरपाय भयेन दैवं सम्प्रार्थयन् पथि न किञ्चित् अपि व्यजानात् द्रक्ष्यामि वेदशतगीतगतिं पुमांसं स्प्रक्ष्यामि किं स्विदपि नाम परिष्वजेयं किं वक्ष्यते स खलु मां क्वनु वीक्षितः स्यात् इत्थं निनाय स भवन्मयमेव मार्गम् भूयः क्रमात् अभिविशन् भवदङ्घ्रिपूतं बृन्दावनं हरविरिञ्च सुराभिवन्द्यम् आनन्दमग्न इव लग्न इव प्रमोहे किं किं दशान्तरम् अवाप न पङ्कजाक्ष पश्यन् अवन्दत भवद्विहृतिस्थलानि पांसुषु अवेष्टत भवच्चरणाङ्कितेषु किं ब्रूमहे बहुजना हि तदापि जाता एवं तु भक्ति तरला विरलाः परात्मा सायं स गोपभवनानि भवच्चरित्र गीतामृत प्रसृत कर्णरसायनानि पश्यन् प्रमोद सरितेव किलोह्यमानो गच्छन् भवद्भवन सन्निधिम् अन्वयासीत् तावद् ददर्श पशुदोह विलोकलोलं भक्तोत्तम आगतिम् इव प्रतिपालयन्तं भूमन् भवन्तमयम् अग्रजवन्तमन्तः ब्रह्मानुभूति रससिन्धुम् इव उद्भवन्तं सायन्तनाप्लव विशेष विविक्तगात्रौ द्वौ पीतनील रुचिराम्बर लोभनीयौ नातिप्रपञ्च धृतभूषण चारुवेषौ मन्दस्मितार्द्रवदनौ स युवां ददर्श दूरात् रथात् समवरुह्य नमन्तमेनम् उत्थाप्य भक्तकुलमौलिमथोपगूहान् हर्षान्विताक्षरगिरा कुशलानुयोगी पाणिं प्रगृह्य सबलो अथ गृहं निनेथ नन्देन साकम् अमिताधरम् अर्चयित्वा तं यादवं तदुदितां निशमय्यवार्तां गोपेषु भूपतिनिदेश कथां निवेद्य नानाकथाभिः इह तेन निशाम् अनैषीः चन्द्रागृहे किमुत चन्द्रभागगृहेनु राधागृहेनु भवने किमु मैत्रविन्देः दूर्थो विलम्बत इति प्रमदाभिरुच्चैः आशङ्कितो निशि मरुत्पुरनाथ पायाः